एकादशस्कन्धः अथैकादशोऽध्यायः श्लोक 1 श्री भगवानुवाच बद्धो मुक्त इति व्याख्या गुणतो मेन वस्तुतः गुणस्य मायामूलत्वात् न मे मोक्षो न बन्धनम् शोकमोहौ सुखं दुःखं देहापत्तिश्च मायया स्वप्नो यथात्मनः ख्यातिः संस्थितिर्न तु वास्तवी विद्या विद्या मम तनु विद्युद्धव शरीरिणाम् मोक्षबन्धकरी आद्ये मायया मे विनिर्मिते एकस्यैव ममांशस्य जीवस्यैव महामते बन्धोऽस्या विद्यया नादिः विद्यया च तथेतरः अत बद्धस्य मुक्तस्य वैलक्षण्यं वदामि ते विरुद्धधर्मिणोस्तात स्थितयोरेकधर्मिणी सुपर्णावेतौ सदृशौ सखायौ यदृच्छयैतौ कृतनीडौ च वृक्षे एकस्तयो खादति पिप्पलान्नम् अन्यो निरन्नोऽपि बलेन भूयान् आत्मानमन्यं च स वेद विद्वान् अपिप्पलादो न तु पिप्पलादः
यो विद्यया युक्तस्तु नित्यबद्धो विद्यामयो यस्तु नित्यमुक्तः देहस्थोऽपि न देहस्थो विद्वान् स्वप्नाद् यथोक्तितः अदेहस्थोऽपि देहस्थः कुमति स्वप्नदृग्यथा इन्द्रियैरिन्द्रियार्थेषु गुणैरपि गुणेषु च गृह्यमानेषु अहङ्कुर्यात् न विद्वान् यस्त्वविक्रियः दैवाधीने शरीरेऽस्मिन् गुणभाव्येन कर्मणा वर्तमानो बुधस्तत्र कर्तास्मीति निबध्यते एवं विरक्तः शयने आसनाटनमज्जने दर्शन स्पर्शन ग्राण भोजन श्रवणादिषु न तथा बध्यते विद्वान् तत्र तत्रादयन् गुणान् प्रकृतिस्थोऽपि असंसक्तः यथा कंसवितानिलः वैशारध्येक्षया संगशितया छिन्न संशयः प्रतिबुद्ध इव स्वप्नात् नानात्वात् विनिवर्तते
यस्युर्वीत संकल्पाः प्राणेन्द्रियमनोधियाम् वृत्तयस्त विनिर्मुक्तो देहस्थोऽपि हि तद्गुणैः यस्यात्मा हिंस्यते हिंस्त्रैः येन किञ्चित् यदृच्छया अर्च्यते वा क्वचित् तत्र न व्यतिक्रियते बुधः न स्तुवीत न निन्देत कुर्वतः साध्वसाधु वा वदतो गुणदोषाभ्यां वर्जितः समदृङ्मुनिः न कुर्यात् न वदेत् किञ्चित् न ध्यायेत् साध्वसाधु वा आत्मा रामो नया वृत्त्या विचरे जडवन्मुनिः शब्द ब्रह्मणि निष्णातो न निष्ठायात् परे यदि श्रमस्तस्य श्रमफलो हि अध्वेनुमिव रक्षतः गां दुग्धदोहामसतीं च भार्या देहं पराधीनमसत्प्रजां च वित्तं त्वतीर्थीकृतमङ्गवाचम् हीनामया रक्षति दुःखदुःखी यस्याब्न मे पावनमङ्गकर्ण
इत्युद्भवः प्राणनिरोधमस्य लीलावतारेप्सित जन्मवा स्यात् वन्ध्यां गिरं तां बिभ्रियान्न धीरः एवं जिज्ञासया पोह्यनानात्वभ्रममात्मनि उपारमेत विरजं मनोमय्यप्य सर्वगे यद्यनीशोदारयितुं मनो ब्रह्मणि निश्चलम् मयि सर्वाणि कर्माणि निरपेक्षः समाचर श्रद्धालुर्मे कथा शृण्वन् सुभद्रालोकपावनीः गायन् अनुस्मरन् कर्णजन्म चाभिनयन् मुहुः मदर्थे धर्म कामार्थान् आचरन् मदपाश्रयः लभते निश्चला भक्तिं मयि उद्धव सनातने तत्संगलब्धया भक्त्या मयि मांस उपासिता तवै मे दर्शितं सद्भिः अंजसा विन्दते पदम् श्री हरये नमः।